प्रियाणान्तव नायाते कश्चन सासिस्तसवाकाः सोभद्रे कां पीलावासेलिम्मा श्रीश्च ते लक्ष्मीश्च पद्माः रात्रेर्पार्श्वे नक्षतरानिरूपामसविनव्यात्तम् इसरामम्म एकाणा सर्पालो हम्म एकाणा हरिः ओम हे हरहु कलेश विकार कंचन वरन विरा सब सकल है तुम्हारे शरण अंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम बचन ध्यान जोला हनुमान की जय। आदो घंटारवं नित्यं देवताह्वानलाञ्छनम् अथ भूशुद्धिः विष्णुशक्तिसमुत्पन्ने शङ्खवे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते सन्ध्यायेत् सर्वविघ्नोपशान्तयेत् तदेव लग्नं सुदिनं तद्नोराज्ञया प्रवर्तमानस्य वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमे पौड़ी जिल्लान्तर्यमुनयोर्मध्ये भागीरथ्यां पूर्वतीरे हेमन्त ऋतो आस्मिन् मासे शुभे शुक्ले पक्षे अद्यः त्रयोदश्यां महापुण्यसुपतितो वासरावासरस्तो भोमवासरान्वितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभराशिस्त्या दीर्घायुः पुष्टे धनदान समृद्ध्यर्थम ऐश्वर्यातन धर्म प्रचारकार्येषु यशो लाभ प्राप्त्यर्थम अष्टलक्ष्म्यस्तेरता सिद्ध्यर्थम ये ये ग्रहाः अनिष्टस्थानस्थाः तेषां ग्रहाणां शुभ एकादशस्थानफलप्राप्त्यर्थम नक्षत्रदिशामार्गे क्रूरमहादशायं हवामहे कविं कवीनामुपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पता सेदसादनं वक्रतुंड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वे तव पाद पंकजं सुरासुरैर्वन्दद्वारान्तरादरसा नित्यपुष्टां करीषिणीं ईश्वरीं ओम धूरसि दुर्बधुर्बन्तं दुर्बतं जोष्मान् दुर्बधितं दुर्भजं वयन् दुर्बा महादेवा नामसि पण्डितमग्नोषस्नितमं बभृतमं जुष्टतमं देवहोतमं माधूपम् आग्रापयामि प्रत्यक्षदीपं सन्दर्शयामि चन्द्रमा मनसो जातचक्षुः सूर्यो अजागित श्रोत्राद्वाश्च प्राणश्च मुखादग्निरजागित प्रत्यक्षदीपं सन्दर्शयामि धूपदीपान्ते आचमन्यं जलं स्थापयामि मनसे दक्षिणाद्रव्यं सम पराजानानं मे अस्तु दासावीरग्धु सर्वागाढग्धसमस्ताये आत्मासानि पराजासानि पाशोसानि प्रेतो असमासो दत्ता आरात्रि पार्थिवग्धो राजाः पेतोर्परा एदामा वेतिष्ठा स आत्मे तुझको गाता अनुवांछित फल पाता। ओम जय गंगे।
पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राय मां पुण्डरीकाक्षस्सर पापो हरो हर त्राय मां पुण्डरीकाक्षस्सर पापो हरो हर सर्वदुःख सर्वदारिद्र सर्वकष्ट हरो आपो वा अग्निरागतनम् आगतनवान् भवदेवं वेद योपामायतनं वेद आयतनवान् अपामायतनं रायतनं वेद आयतनवान् आपो वै वायोरायतनम् आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति आयतनवान् भवति आपो वा अमुष्यितवा तपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेपामायतनम् आयतनवान् भवति यः चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते पूर्ववस्वा श्रीगङ्गादेव्यै नमः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाण्यस्यन्तु प्रदक्षिणां पदे पदे प्रार्थयेत् विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकल यजगद्विताय नागाननाय श्रुतिया जैवेशताय गौरीसुताय गणनाथ नमो नमस्ते या स्त्री स्वयं सुकृतिनं भवनी स लक्ष्मी पापात्मनां कृत्य हृदये सुबुद्धे श्रद्धा सुतां कुलजनं प्रवास्य लज्जातां तां नतासु परिपालयदे विश्वं सर्वदापि निर्मुक्तो धनधान्यसुतान् विश मनुष्यो मात्रसादेन भविष्यति न संशया समृद्धं सौभाग्यं सकल श्रुतीनां सर्वमूर्तं सुमनसा सुधा सौन्दर्यं ते सलिलमशिवं न समयतु हरिद्रान्मार्तण्डस्फुटकफटहेरम्